स चापि गदया दैत्यः सर्वा एवाहनपृथक् मातृः कोपसमाविष्टो रक्तबीजो महासुरः तस्य बहुधा शक्तिशूलादिभिर्भुवि पपातयो वै रक्तौघस्तेनासञ्चतसोऽसुराः तैश्चासुरासृक्सम्भूतैरसुरहे सकलं जगत् व्याप्तमासीत्ततो देवा भयमाजग्मुरुत्तमं तान् विष्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरा उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु मक्षस्त्रपातसम्भूतान् रक्तबिन्दून्महासुरान् रक्तबिन्दोः प्रतीक्षत्वं वक्त्रेणानेन वेगिना भक्षयन्ति चरणे तदुत्पन्नान् महासुरान् एवमेष क्षयं दैत्यः क्षीररक्तो गमिष्यति।